ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्भ त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। हरि ओम्। भगवद्गीता 7th chapter 19th శ్లోక నుంచి సంగీత గారు 19th. हरि ओम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः రైట్ వక్ల గారు నెక్స్ట్. कामैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया. రైట్ రామచందర్ గారు నెక్స్ట్. हरि ओम माता जी। हरि यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। రైట్ పావని నెక్స్ట్. सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान्। రైట్ నాగలత నెక్స్ట్. हरि ओम माताजी। హరి ఓం. अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। రైట్ నెక్స్ట్ శేషు గారు. अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम्। రైట్ నెక్స్ట్ సంగీత. नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। రైట్ नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम्. नेक्स्ट वेदाहं समतीतानि वेदाहं वेदः अहं समतीतानि वर्तमानानि चार्जुन वर्तमानानि च अर्जुन भविष्याणि च भूतानि भविष्याणि च भूतानि मां तु वेद न कश्चन मां तु वेदः न कश्चन. రైట్ वेदाहं समतीतानि वेदाहं समतीतानि वेदाहं समतीतानि वर्तमानानि चार्जुन वर्तमानानि चार्जुन वर्तमानानि चार्जुन भविष्याणि च भूतानि भविष्यानि च भूतानि
भविष्यानि च भूतानि मां तु वेद न कश्चन। मां तु वेद न कश्चन मां तु वेद न कश्चन చెప్పండి. वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन రైట్. రామచంద్ర గారు. वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। సంగీతం. वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। పావని. वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। రైట్. శేషు గారు. वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। రైట్. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాణి చ భూతాని మాం తు వేద న కశ్చన. నెక్స్ట్. ఇచ్ఛా ద్వేష సముత్థేన. ఇచ్ఛా ద్వేష సముత్థేన. టేక్ ఇట్ హౌత్. ద్వంద్వమోహేన భారత. ద్వంద్వమోహేన భారత. సర్వభూతాని సమ్మోహం. సర్వభూతాని సమ్మోహం. सर्गे यान्ति परन्तप. सर्गः सर्गे यान्ति परन्तप. ఈజీ. ఇచ్ఛా ద్వేష సముత్థేన. इच्छा द्वेषसमुत्थेन इच्छा द्वेषसमुत्थेन ద్వంద్వమోహేన భారత. द्वन्द्वमोहेन भारत द्वन्द्वमोहेन भारत సర్వభూతాని సమ్మోహం. सर्वभूतानि सम्मोहं सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप. सर्गे यान्ति परन्तप सर्गे यान्ति परन्तप इच्छा द्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप రైట్. రామచంద్ర గారు. इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। శ్రీదేవి గారు. इच्छान्वेषसमुन्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप లలిత గారు. इच्छा द्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। రాజమణి గారు. इच्छा द्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। రైట్. హేమలత గారు.
इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। రైట్. సుమగారు. इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप. नेक्स्ट. येषां त्वन्तगतं पापं येषां तु अन्तगतं पापं तु प्लस अन्तगतं त्वन्तगतं जनानां पुण्यकर्मणां जनानां पुण्यकर्मणाम् अण अण ते द्वन्द्वमोहविनिर् सॉरी ते द्वन्द्वमोहनिर्मुक्ताः ते द्वन्द्वः मोहनिर्मुक्ताः भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं येषां त्वन्तगतं पापं येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां जनानां पुण्यकर्मणां जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः ते द्वन्द्वमोहनिर्मुक्ताः ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. रामचंद्र गाరు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रता. संगीता. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. पावने. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. नागलता. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. రైట్. శేషు గారు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. రైట్. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. नेक्स्ट. जरामरणमोक्षाय जरामरणमोक्षाय मामाश्रित्य यतन्ति ये
माम् आश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् ते ब्रह्म तत् विदुः कृत्स्नम् विदुः कृत्स्नम् सौंड वस्तुंది अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म च अखिलम् ओके राइट जरा मरण मोक्षाय जरामरणमोक्षाय जरामरणमोक्षाय मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् ते ब्रह्म तद्विदुः कृत्स्नम् ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् रामचंद्र का जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म त्वद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् राइट श्रीदेवी गाరు जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् राइट ललिता गाరు जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् राइट राजमणि गाరు जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् राइट हेमलता गाరు जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् श्वेता गाరు हरि ओम माताजी हरि जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् राइट सुम गाరు ओके सुम गाరు లేరు जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् कर्म च अखिलम् नेक्स्ट लास्ट साधिभूताधिदैवं मां स अधिभूतादि स अधिभूतम् अधिदैवम् ओके अधिभूतम् अधिदैवम् अधियज्ञम् नेक्स्ट साधियज्ञं च ये विदुः स अधियज्ञं च यः विदुः प्रयाणकालेऽपि च मां प्रयाणकालः अपि च मां ते विधुर्युक्तचेतसः ते विदुः युक्तचेतसः राइट साधिभूताधिदैवं मां साधिभूताधिदैवं माम् साधिभूताधिदैवं माम् साधियज्ञं च ये विदुः
साधियज्ञं च ये विदुः साधियज्ञं च ये विदुः प्रयाणकालेऽपि च माम् प्रयाणकालेऽपि च माम् प्रयाणकालेऽपि च माम् ते विधुर्युक्तचेतसः ते विदुर्युक्तचेतसः ते विदुर्युक्तचेतसः साधिभूताधिदैवं माम् साधियज्ञं च ये विदुः प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः రామచంద్ర గారు साधिभूताधिदैवं माम् साधियज्ञं च ये विदुः प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः సంగీత साधिभूतादिदैवं माम् साधियज्ञं च ये विदुः प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः శేషు గారు साधिभूतादिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः పావని साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः రైట్ నాగలత साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः రైట్ రాజమణి గారు साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः రైట్ శ్వేత గారు साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः హేమలత గారు साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः శ్రీదేవి గారు साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः లలిత గారు साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः రైట్ साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः श्वेत गारु ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां
योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। రామచందర్ గారు. ఓం తత్సత్ इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। రైట్. ఓకే, సో ఇక్కడికి మన 7th చాప్టర్ చాంటింగ్ అయిపోయింది. రేపు సండే గురుదేవుల ఆరాధన దినోత్సవం. సో ఆరాధన స్పెషల్ టాక్ ఉంటుంది సేమ్ టైం. దాని తర్వాత మండే నుంచి 8th చాప్టర్ స్టార్ట్ చేద్దాం. ఓకే, రైట్. ఓం శాంతి శాంతి శాంతి. హరి ఓం శ్రీ గురుభ్యో నమః. హరి ఓం.